इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादः। आदौ मुख्य वार्ताः। भारत चीन देशयोः ट्वांग सिम्नी चलायमान विवाद विषये रक्षामन्त्री राजनाथ सिंहः संसदि उक्तवान् यत् अस्मत् सैनिकाः सजगाः सक्षमाश्च सन्ति राष्ट्रस्य सीमाक्षेत्राणां रक्षणे। एकाधिक द्विसहस्रतमे वर्षे संसद भवने आततायिभिः कृतप्रहारे निहतेभ्यः वीरबलदातृभ्यः संसद परिसरे उपराष्ट्रपतिना राज्यसभायाः सभापतिना अन्यैः नेतृभिश्च श्रद्धाञ्जलिः प्रदत्ता। G20 वित्तविभागानां केन्द्रीय कोषागाराणाञ्च उपप्रमुखाणां प्रथमोपवेशनम् अद्य बेंगलुरू नगरे प्रारभत। G20 कार्यसमूहस्य उपवेशनं सम्बोधयन् शेरपा अमिताभ कान्तः अवोचत् यत् G20 इति तस्मिन् समये महत्वपूर्णां भूमिकां निरवहत् यदा सम्पूर्णविश्वम् आर्थिकरूपेण प्रभावितम् आसीत्। अद्य गुजरातराज्यस्य गांधीनगरे भूपेन्द्रपटेलेन राज्यस्य मुख्यमन्त्रिरूपेण कार्यभारं गृहीतम्। अपि च क्रीडावार्तायाम्, अद्य कतरे फीफा पादकन्दुक विश्वचषक प्रतिस्पर्धायां उपान्तिमचक्रीया श्रृंखला प्रारप्स्यते। अथ वार्ताः विस्तरेण। भारत चीन देशयोः ट्वांग सिम्नी विषये रक्षामन्त्री राजनाथ सिंहः संसदि उक्तवान् यत् अस्मत् सैनिकाः सजगाः सक्षमाश्च सन्ति राष्ट्रस्य सीमाक्षेत्राणां रक्षणे। ध्यातव्यमस्ति यत् अरुणाचलप्रदेशस्य ट्वांग क्षेत्रे यत्र चीनदेशस्य सीमारम्भः भवति तत्र उभयोः देशयोः सैनिकदलयोः हिंसक साम्मुख्यात् नैके सैनिकाः व्रणिताः सन्ति, परं गंभीर आघातः न कस्मिन्नपि सैनिके अभवत् इत्यपि श्रीमता रक्षामन्त्रिणा प्रोक्तम्। मन्त्रिणा स्पष्टीकृतं यत् सैनिकदलयोः साम्मुख्ये सति भारतीयसैनिकैः चीनीसैनिकाः वीरतया अपसारिताः। अन्ते च सैन्याधिकारिणां हस्तक्षेपानन्तरं चीनीसैनिकाः स्वस्थानं प्रति प्रस्थिताः इत्यपि श्रीसिंहेन निगदितम्। एकाधिक द्विसहस्रतमे वर्षे संसद भवने आततायिभिः कृतप्रहारे निहतेभ्यः वीर बलिदातृभ्यः संसद परिसरे उपराष्ट्रपतिना राज्यसभायाः सभापतिना च जगदीप धनखडेन लोकसभाध्यक्षेण ओम बिरला वर्येण प्रधानमन्त्रिणा नरेन्द्रमोदिना अन्यैः नेतृभिश्च श्रद्धाञ्जलिः प्रदत्ता। एकस्मिन् सन्देशे प्रधानमन्त्रिणा उक्तं यत् राष्ट्रेण तेषां सेवायाः साहसस्य बलिदानस्य च विस्मरणं कर्तुं कदापि न शक्यते। अपि च विधिमन्त्रिणा किरेण रिजिजुना अपि वीरसैनिकेभ्यः श्रद्धाञ्जलिः अर्पिता। G20 वित्तविभागानां केन्द्रीय कोषागाराणाञ्च उपप्रमुखाणां प्रथमोपवेशनम् अद्य बेंगलुरू नगरे प्रारभत। उपवेशने वैश्विक आर्थिक परिदृश्यं वित्तीयहानीनां पर्यवेक्षणम् अन्ताराष्ट्रिय कराधानं दृढवैश्विक वित्तीय संरचनायां परिष्कारः वित्तस्य सततव्यवस्था वित्तीय समावेशनम् आदिनां प्रकरणानां चर्चा जाता। भारतस्य अध्यक्षतायां G20 कार्यसमूहस्य उपवेशनम् अद्य मुम्बईनगरे प्रारब्धम्। अस्य प्रथमसत्रस्य उपवेशनं सम्बोधयन् शेरपा अमिताभकान्तः अवोचत् यत् G20 इति तस्मिन् समये महत्वपूर्णां भूमिकां निरवहत् यदा सम्पूर्णविश्वम् आर्थिकरूपेण प्रभावितम् आसीत्। तेनोक्तं यत् G20 विकासकार्यसमूहस्य इदम् उपवेशनं विश्वस्य असहजस्थितौ प्रचलति। श्रीकान्तेन उक्तं यत् भारतेन G20 अध्यक्षता कोविड संक्रमणकाले वैश्विक आर्थिक आपदायाः च मध्ये प्राप्ता। वर्तमानसमये जलवायोः आपदात् मुक्तये पर्याप्त वित्तीय सहायतायाः क्रियान्वयनस्य अभावात् वैश्विक आपूर्ति श्रृंखला बाधिता अस्ति। भारतेन मन्यते यत् प्रत्येकस्मिन् विपत्तौ अवसरस्य प्रचुर सम्भावना भवति। तेन उक्तं यत् अल्पविकसित विकसित राष्ट्राणि विवरण प्रबन्धन कौशलं विना प्रौद्योगिक क्षेत्रे अग्रे गन्तुं न प्रभवन्ति। अपि च भारत प्रशासनं
राष्ट्रे सम्यक् प्रशासनिक गुणवत्ता विवरणिकायाः प्रबन्धनेन अग्रे गच्छति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अद्य गुजरात राज्यस्य गांधीनगरे भूपेन्द्र पटेलेन राज्यस्य मुख्यमंत्री रूपेण कार्यभारं गृहीतम्। अपि च ऋषिकेश पटेल, राघवजी पटेल प्रभृतिभिः मन्त्रिभिः शपथग्रहणं कृतम्। अस्मद्वार्ताहरानुसारं भूपेन्द्र पटेलस्य नूतन मन्त्रिपरिषदि षोडश मन्त्रिणः सन्ति, येष् पूर्वमन्त्रिणः वरिष्ठ विधायकाश्च सम्मिलिताः सन्ति। गृहमन्त्रिणा अमितशाहेन चीन प्रकरणे प्रत्यारोपितं यत् विपक्षेण राजीव गांधी फाउंडेशन इत्यनेन विदेशी अंशदान नियमन विधेः उल्लंघनस्य प्रश्नात् ध्यानम् अपाकर्तुं भारत चीन राष्ट्रयोः विवादं प्रस्तूयते। अद्य संसदः बहिः वार्ताहरैः सह चर्चायां तेन उक्तं यत् राजीव गांधी फाउंडेशन इत्यस्मै 5-2000तमवर्षतः 7-2000तमवर्षकाले चीनी दूतावासेन 25,00,000-1,00,000 रूप्यकाणाम् अनुदानं प्रदत्तम्। यद्धि विदेशी अंशदान विधेः FCRA इत्यस्यानुसारं अनुचितं वर्तते। श्रीशाहेन उक्तं यत् लोकसभायाम् अस्मिन् विषये प्रश्नैकः सूचीबद्धः आसीत्, परन्तु कांग्रेसदलेन अन्य विपक्षिदलैः च सदनस्य कार्येष् बाधा समुत्पादिता। तेन उक्तं यत् यावत् नरेन्द्रमोदिनः प्रशासनं वर्तते तावत् कोऽपि भारतस्य अंशमात्रमपि भागं ग्रहीतुं न शक्नोति। अद्य सायंकाले 5 प्रधानमन्त्रिणा नरेन्द्रमोदिना श्री अरविन्दो वर्यस्य 50-तम वर्षस्य जन्मदिवसोपलक्ष्ये आयोज्यमानं एकं अन्तर्जालीय कार्यक्रमं सम्बोधितम्। प्रधानमन्त्रिणा एकस्मिन् सन्देशे उक्तं यत् अस्माकं राष्ट्रं सर्वदा अरविन्दो वर्यस्य महत् योगदानाय कृतज्ञताम् अनुभवति। अस्मद्वार्ताहरेण प्रोक्तं यत् अयं कार्यक्रमः स्वतन्त्रतायाः अमृत महोत्सवान्तर्गतं पुदुच्चेरी नगरस्य कलाई संगमे आयोज्यते। कार्यक्रमे प्रधानमन्त्रिणा अरविन्दोवर्यस्य सम्माने एकं स्मारकपणकं पत्रप्रेषणी चिटिका च विमोच्यते। अस्मिन् अवसरे तेन एका सभा अपि सम्बोधयिष्यते। अन्ते क्रीडावार्तायाम्, अद्य कतर इति क्षेत्रे फीफा पादकन्दुक विश्वचषक प्रतिस्पर्धायां उपान्तिमचक्रीया श्रृंखला प्रारप्स्यते। अद्य रात्रौ 12:30 अर्जेन्टीना राष्ट्रं विरुध्य क्रोएशिया राष्ट्रं क्रीडिष्यति। श्वः द्वितीये उपान्तिमचक्रे मोरक्को फ्रांस राष्ट्रयोः संघर्षः भविष्यति। अन्तिमा स्पर्धा च रविवासरे भविष्यति। अन्ते मुख्यवार्ताः पुनरेकवारम्। भारत चीन देशयोः ट्वांग सिम्नी विषये रक्षामन्त्री राजनाथ सिंहः संसदि उक्तवान् यत् अस्मत् सैनिकाः सजगाः सक्षमाश्च सन्ति राष्ट्रस्य सीमाक्षेत्राणां रक्षणे। 1,2000तमे वर्षे संसद भवने आततायिभिः कृतप्रहारे निहतेभ्यः वीरबलदातृभ्यः संसद परिसरे उपराष्ट्रपतिना, राज्यसभायाः सभापतिना जगदीप धनखडेन अन्यैः नेतृभिश्च श्रद्धाञ्जलिः प्रदत्ता। G20 वित्त विभागानां केन्द्रीय कोषागाराणां च उपप्रमुखाणां प्रथमोपवेशनम् अद्य बेंगलुरु नगरे प्रारभत। G20 कार्यसमूहस्य उपवेशनं सम्बोधयन् शेरपा अमिताभकान्तः अवोचत् यत् G20 इति तस्मिन् समये महत्वपूर्णां भूमिकां निरवहत् यदा सम्पूर्णविश्वम् आर्थिकरूपेण प्रभावितम् आसीत्। अद्य गुजरातराज्यस्य गांधीनगरे भूपेन्द्र पटेलेन राज्यस्य मुख्यमन्त्रिरूपेण कार्यभारं गृहीतम्। अन्ते क्रीडावार्तायाम्, अद्य कतरे फीफा पादकन्दुक विश्वचषक प्रतिस्पर्धायाम् उपान्तिमचक्रीया श्रृंखला प्रारप्स्यते।